कल्याणवृष्टिभिः वा मृतपूरितामिः लक्ष्मी स्वयंवर्णमङ्गल दीपिकामि सेवा विरम्ब तव पादसरोजमूले मनसि पाक्यवताम् जनाना एतावदेव े सान्निध्यमुद्यतरुणायुत सोदरस्य विग्रहस्य परया सुधयाप्युदस्य एष त्व नाम कर्षा कति वा न सन्ति ब्रह्मादय प्रतिभवम् कलयाभिभूतः सिद्धिरासे यः पादयोत्सव सकृत्रणतिं करोति न द्वासकृत्रिपुरसुन्दरितावकीनम् कारुण्यकन्दलितकान्तिभरं कटाशम् कन्दर्पकोटिसुभगास्वै भक्तिभाज तरुणि भुवनत्रये यन्ति करुणिर्भुवनत्रयेकारमेव तमनाम गृणन्ति वेद मातस्त्रिकोणनि भविता करलस्य वेनः नाश्वासनाय यति मातरिदम् तवासम् देहस्य शश्वरमृता प्लुतशीलस्य सर्वज्ञतां वा पटुताम् प्रसूते देवी त्वदङ्ग्रिसरसिभयो प्रणाम ेषु कारुण्यवारिति विरम्ब भवत्कथा आलोकय त्रिपुरसुन्दरि मामदायि एव भक्तिभरितम् त्वयि भद्रूतम् अन्ते करेष्वपि मनासि निधाय च मेव लक्षेषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकय त्रिपुरसुन्दरि मां कदापि नूनं मया तु सदृशं करुणैकपातम् जातो जनिष्यति जनो न इम्ना मधुर्यवमिहत्रिपुरादि वा वासे मारा किरीटमदवारणमालनीय तान् सेवते वसुमती स्वयमेव श्री सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरो दुरिता मरणो दतानि मामेव मातरशम् कलयन्तु नान्यम् कल्पोपसंकृतिषु कल्पितनाण्डवस्य देवस्य खण्डपरशोपरभैरवस्य पाशाङ्कुशै शवशरासन तव लग्नं सदा भवतु मातरिदं तवानम् ते तेजः परं बहुल कुम्कुमपङ्कशोणम् हास्वत्किरीटममृतां मध्ये दुर्लभ मिह त्रिपुरे गृह्णन्ति त्वत्तेजसा सा परिणतम् विरदाधिभूतम् सौख्यम् धनोति सरसिरुह सम्भवारे त्रय सम्पुटेन महता मन्त्रेण सन्दीलितम् श्रोत्रम् यत् प्रतिभा रितादर्ति दीर्घसुक्तिभारभरिता जागर्ति दीर्घमय इति श्रीमत्परमास्य हृाज आचार्य श्रीगोविन्दभगवत्पूज्य शिष्यस्य श्रीमत् शङ्करभगवतकृतौ ्याष्टिस्तवः <tallaya> सम्पू <rastis tava sanom> <sambu>